स्फुरत् तीव्रं सुदर्शनम् भास्करकोटि तुल्यं सुरद्विषाम् प्राणविनाशि विष्णोः चक्रम् सदाहम् शरणम् प्रपद्ये विष्णोर्मुकोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्त तं पाञ्चजन्यम् शशिकोटिशुभ्रम् शङ्खं सदाहं शरणं प्रपद्ये हिरन्मयीम् मेरुसमानसाराम् रुसमानसाराम् दैत्यकुलैकहन्त्रीम् वैकुण्ठ गदां गदाम् शरणं प्रपद्ये रक्षोऽसुराणाम् कठिनोऽग्रकण्ठच्चेदक्षर रक्षो शोणित दिग्धदारम् तम् नन्दकम् नाम हरेः प्रदीप्तम् खड्गं सदाहं शरणं प्रपद्ये यज्ञानिनादश्रवणात्सुराणाम् चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशिनिबानवर्षी षाङ्गम् सदाहं शरणं प्रपद्ये इमम् हरेः पञ्चमहायुधानाम् स्तवम् पठेत्योऽनुदिनम् प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृत्सयापत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा मनाकुलात्मा सुखी भवेत्तत्कृत सर्वरक्षः सशङ्खचक्रं स गदासिषाङ्गम् पीताम्बरम् कौत्सुभवत्स चिह्नम् श्रिया समेतोज्ज्वलशोभिताङ्गम् विष्णुम् सदाहं शरणं प्रपद्ये जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्याम् नारसिंहश्च सर्वतः पातु केशवः इति श्रीपरमहंस परिव्राजकाचार्य श्रीमच्छङ्कराचार्यविरचितम् पञ्चायुधस्तोत्रं सम्पूर्णम्